देशे खाद्यतेलानां गृहोत्पादवर्धनाय आयातनिर्भरतां च न्यूनां कर्तुं केन्द्रप्रशासनेन निर्णीतम्। मन्त्रिमण्डलेन खाद्यतेलानां कृते 40+1,10,000 राष्ट्रिय मिशन ऑयल पाम इति एतस्मै अनुमतम्। रक्षामंत्री राजनाथ सिंह डिफेंस इंडिया स्टार्टअप चैलेंज 5.0 उद्घाटयिष्यति। कार्यक्रमस्य अनुसारेण सेवाः अथ DPSU द्वारा समस्याविवरणानि अपि प्रकाशयिष्यन्ते। देशे भाजपादलस्य जनाशीर्वाद यात्राः आरब्धाः। अस्मिन् यात्रायां विदेश राज्यमन्त्री मीनाक्षी लेखी पूर्वी देहल्यां जनताभ्यः आशीर्वादं स्व्यकरोत्। प्रायः 36 किलोमीटर मितस्य यात्रा प्रारब्धा। कोरोना विरुद्ध सूच्यौषध प्रयोगाभियाने भारतदेशः शीघ्रतया अग्रेसरति। केन्द्रीय स्वास्थ्य एवं परिवार मन्त्रालयानुसारेण देशे अधुना यावत् 57,56,कोटितः अधिकाः जनाः सूच्यौषधं स्वीकृतवन्तः। विदेश मंत्री डॉक्टर एस जयशंकरः न्यूयॉर्क राज्ये संयुक्त राष्ट्र रक्षा परिषदिः प्रौद्योगिकी शान्ति स्थापना विषये च मुक्त विवाद सभायाः अध्यक्षतां कृतवान्। स्वसंबोधने उक्तं यत् 21 शताब्द्यां शान्ति स्थापनायै प्रौद्योगिकीं नवाचारं च सशक्तं परिस्थितिकीं तन्त्रेण साकं युतं भवेत्, येन कठिन परिस्थितिषु अपि शान्ति स्थापना अभियानेषु साहाय्यं भवेत्। अफगानिस्ताने तालिबानस्य विरुद्धं जनानां विरोधस्य आरम्भः। तालिबानस्य आतङ्कवादिभिः विरोधप्रदर्शनानां खण्डनम् आरब्धवन्तः। विरोधप्रदर्शनसमये तालिबानस्य आतङ्कवादिभिः भुशुण्डीप्रहारे जनयात्राणां मृत्युः अभवत्, यत्र 15 जनाः व्रणिताः। अभिवादये, हमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं DD न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः आध्यक्षे बुधवासरे मन्त्रिमण्डलस्य उपवेशने कृषकाणां धनार्जनं द्विगुणितं कर्तुं महत्वपूर्णाः निर्णयाः स्वीकृताः। प्रशासनं नेशनल मिशन ऑन एडिबल ऑयल इत्योपरि 11,000 कोटितः अधिक व्ययाय अनुमतिं दत्तवान्। केंद्र की नरेंद्र मोदी सरकार रोपड़ सामग्री होती थी, उसके लिए अनुदान 12,000 रुपया प्रति हेक्टेयर दिया जाता था। अब इसको बढ़ाकर 29,000 रुपया प्रति हेक्टेयर कर दिया गया है। रोपड़ सामग्री मतलब पौध की कमी को दूर करने के लिए 15 हेक्टेयर तक की नर्सरी को 80 लाख रुपया या देश में अन्य किसी भी राज्य में बने, और पूर्वोत्तर और अंडमान क्षेत्र में 1 करोड़ तक की सहायता देने का भी निर्णय आज किया गया है। संपूर्ण योजना में 11,000 करोड़ रुपए भारत सरकार खर्च करेगी। राज्य सरकार और भारत सरकार की देश भर में 60-40 और पूर्वोत्तर क्षेत्र में 90-10 की हिस्सेदारी के हिसाब से यह काम आगे बढ़ेगा। मन्त्रिमण्डलस्य निर्णयेषु मुख्यतः उत्तरपूर्वी राज्येषु विशेषम् अवधानमस्ति। प्रशासनस्य निर्णयेन खाद्यतैले निर्भरता न्यूना भविष्यति। एवञ्च नॉर्थ ईस्टर्न एग्रीकल्चरल कॉर्पोरेशन लिमिटेड इति संस्थानस्य पुनरुत्थानस्य निर्णयः अपि स्वीकृतः। रक्षामंत्री राजनाथ सिंह अद्य नवदिल्ल्याम् आभासीय उपवेशनद्वारा डिफेंस इंडिया स्टार्टअप चैलेंज डिस्क
5.0 इति कार्यक्रमस्य आरम्भं करिष्यति। प्रथमचतुर्णां संस्करणानां तुलनया डिस्क 5.0 इत्यस्मिन् अनेकाः द्वन्द्वाः भविष्यन्ति। रक्षाप्रौद्योगिकीम् उपकरणपरिकल्पनाम् उत्पादनक्षमतां च वर्धनं कर्तुम् अस्य पारिस्थितिकीतन्त्रस्य लाभस्वीकरणे महत्त्वपूर्णः पदक्षेपः भविष्यति। एतान् कार्यक्रमान् नवीन अवधारणां प्रति अधिकम् उन्मुखं निर्मातुं नव उद्यमिषु रचनात्मकदृष्टिकोणस्य विकासाय एतत् साहाय्यरूपेण सिद्धः भविष्यति। रक्षामन्त्रालयः 2021-22 इति वित्तवर्षस्य कृते इनोवेशन फॉर डिफेंस एक्सीलेंस इति उत्कृष्टरक्षा नवाचारमाध्यमेन गृह्यक्रयणाय 1,000 कोटि रूप्यकाणि निर्धारितानि। रक्षामन्त्री पूर्वमेव वैमानिकक्षेत्रे नवाचारान् वर्धयितुम् आगामि 5 वर्षाणां कृते 500 कोटि रूप्यकात्मकस्य राशेः स्वीकृतिं दत्तवान् आसीत्। विदेशमन्त्री डॉक्टर एस जयशंकरः न्यूयॉर्क राज्ये संयुक्तराष्ट्र रक्षा परिषदि प्रौद्योगिकी शान्ति स्थापनाविषये च मुक्तविवादसभायाः अध्यक्षतां कृतवान्। विदेशमन्त्रिणा स्वसम्बोधने उक्तं यत् 21 शताब्द्यां शान्तिस्थापनयै प्रौद्योगिकीं नवाचारं च सशक्तं परिस्थितिकी तन्त्रेण साकं युतं भवेत्, येन कठिनपरिस्थितिषु अपि शान्तिस्थापना अभियानेषु साहाय्यं भवेत्। एतेन शान्ति अभियानानां कृते प्रौद्योगिकी मञ्चस्य यूनाइटेड अवेयर इति एतस्य प्रारम्भे भारतस्य समर्थनस्य अपि घोषणा कृता। जयशंकरेण उक्तं यत् भारतदेशः संयुक्तराष्ट्र शान्ति सैनिकानां सुरक्षानिर्णयस्य क्रियान्वयने विश्वसिति। तेन शान्तिरक्षकेभ्यः श्रद्धाञ्जलिः अपि अर्पिता। First, we must focus on operationally proven, cost-effective, widely available, reliable and field serviceable technologies. They must also prioritize mobility, both in the sense of agile maneuverability of mission assets and in the sense of use of mobile, digital or IT platforms. Second, we need a sound information and intelligence foundation. Only this will ensure early warning and mobilizing a coherent and early response. It therefore gives me great pleasure to announce that India is supporting the UN in the rollout of Unite Awareness Platform across select peacekeeping missions. Thirdly, we must contribute to ensuring that technological improvements are continuous and are available on the ground in the gear that peacekeepers carry and the weapons and tools that they use to enhance their mobility, performance, endurance, range, and load carrying capabilities while guaranteeing their safety and security. Fourthly, consistent training and capacity building of peacekeepers in the realm of technology needs attention and investment. अफगानिस्ताने तालिबानस्य विरुद्धं जनानां विरोधस्य आरम्भः। तालिबानस्य आतङ्कवादिनः विरोधप्रदर्शनानां खण्डनम् आरब्धवन्तः। विरोधप्रदर्शनसमये तालिबानस्य आतङ्कवादिभिः भुशुण्डीप्रहारे जनत्रयाणां मृत्युः अभवत्, यत्र 15 जनाः व्रणिताः। प्रत्यक्षदर्शिनाम् अनुसारेण आतङ्कवादिभिः आक्रमणं तदा कृतं यदा तत्रत्य स्थानीयजनाः नगरस्य मुख्यमार्गे अफगानिस्तानस्य राष्ट्रियध्वजस्थापनस्य प्रयासं कुर्वन्तः सन्ति स्म। अगस्त मासस्य 19 दिनाङ्कतः अगस्त मासस्य 25 दिनाङ्कपर्यन्तं विश्वे संस्कृतसप्ताहः आचर्यते। एतस्मिन् अवसरे देशे विश्वे च अनेके कार्यक्रमाः आयोजिताः भविष्यन्ति। गतदिने प्रधानमन्त्री नरेन्द्र मोदी अपि पत्रद्वारा देशवासिभ्यः शुभकामनाः प्रकटितवान्। स्वकीयपत्रे तेन कथितं यत् एतत् ज्ञातवतः मम प्रसन्नता जाता यत् 19तः 25 अगस्तपर्यन्तं संस्कृतसप्ताहस्य आयोजनं क्रियते इति। संस्कृतभाषायाः प्रचारप्रसाराभ्यां सह युक्तेभ्यः भाषाविद्भ्यः विद्वज्जनेभ्यः च हार्दिक्यः शुभकामनाः। संस्कृतभाषायाः तस्याः साहित्ये च अस्माकं समृद्धं रिक्थं जीवनस्य सर्वेण क्षेत्रेण सह युक्तं ज्ञानं च समाहितम् अस्ति। एषा भाषा विपुलस्य साहित्यसमूहस्य भारतीयस्य ज्ञानस्य, विज्ञानस्य, संस्कृत्याः, संस्कारस्य, दर्शनस्य, मूल्यानां च अभिव्यक्तेः वाहिका अस्ति।
विश्वस्य प्राचीनतमासु भाषासु अन्यतमा संस्कृतभाषा बहवीनां भाषाणां संस्कृतीनां च अस्तित्वस्य आधारः अस्ति। अस्माकं पूर्वजाः अस्माकं मनीषिणः स्वीयया तपस्यया एतां भाषां सर्वाभ्यः महत्तरां वैज्ञानिकभाषां कृतवन्तः। एषः आनन्दस्य विषयः अस्ति यत् अद्य तन्त्रज्ञानस्य माध्यमेन संस्कृतम् अधिकाधिकान् जनान् सहजतया प्राप्नुवत् अस्ति। विश्वे सर्वत्र संस्कृतभाषां प्रति जनानाम् अनुरागः वृद्धः अस्ति। संस्कृतस्य प्रचारप्रसारयोः कृते संस्कृतसंवर्धनप्रतिष्ठानस्य द्वारा क्रियमाणाः प्रयासाः प्रशंसनीयाः सन्ति। मम विश्वासः अस्ति यत् संस्कृतसप्ताहस्य आयोजनं जनेषु विशेषतः युवसु अस्माकं सांस्कृतिकपरम्परां प्रति काञ्चित् नवां रुचिं नवम् उत्साहं च उत्पादयितुं महत्त्वपूर्णं योगदानं करिष्यति। आयोजनस्य सफलतार्थं हार्दिक्यः शुभकामनाः। भारतीय जनता पार्टी द्वारा बुधवासरे अपि तृतीय दिवसे जन आशीर्वाद यात्रा प्रारब्धा। अस्मिन् यात्रायां विदेश राज्यमन्त्री मीनाक्षी लेखी पूर्वी देहल्यां जनताभ्यः आशीर्वादं स्व्यकरोत्। प्रायः 36 किलोमीटर मितस्य यात्रा नवीन शाहदरा मयूरविहार क्षेत्रात् प्रारब्धा। कोरोना विरुद्ध सूच्यौषध प्रयोगाभियाने भारतदेशः शीघ्रतया अग्रे सरति। केन्द्रीय स्वास्थ्य एवं परिवार मंत्रालय अनुसारेण देशे अधुना यावत् 57,56,50 कोटितः अधिकाः जनाः सूच्यौषधं स्वीकृतवन्तः। एतस्मिन् अभियाने साम्प्रतं यावत् 18 तः 44 आयुपर्यन्तं 53,22 कोटि जनाः सूच्यौषधं प्राप्तवन्तः। बुधवासरे सायं 7 वादनपर्यन्तम् 81,048 लक्ष जनाः सूच्यौषधं प्राप्तवन्तः। तत्रैव 18 तः 44 आयुवर्गे 93,025 लक्ष जनाः स्वकीय प्रथमसूच्यौषधं प्राप्तवन्तः। कोरोना प्रकरणेषु न्यूनतां दृष्ट्वा उत्तरप्रदेशे सर्वकारेण 8मी कक्षापर्यन्तं विद्यालयानाम् उद्घाटनं कर्तुं निर्णयः स्वीकृतः। मुख्यमन्त्रिणा योगी आदित्यनाथेन राज्ये प्रथमकक्षातः 5मी कक्षापर्यन्तं 6 कक्षातः 8मी कक्षापर्यन्तं च विद्यालयानाम् उद्घाटनाय आदेशः दत्तः। एतस्य आदेशस्य अनुसारेण अगस्त मासस्य 23 दिनाङ्कात् 6ठी कक्षातः 8मी कक्षापर्यन्तं विद्यालयाः उद्घाटिताः भविष्यन्ति। तत्रैव कक्षा प्रथमतः 5मी पर्यन्तं विद्यालयानाम् उद्घाटनं सितम्बर मासस्य प्रथमदिनाङ्कात् भविष्यति। कक्षाः द्विगणेषु चलिष्यन्ति। प्रथमः महाप्रातः 8 वादनतः 12 वादनपर्यन्तं, द्वितीयः गणः च 12:30 वादनतः सायं 4:30 वादनपर्यन्तं चलिष्यति। विद्यालय आगमनात् पूर्वम् अभिभावकानाम् अनुमतिः अनिवार्या भविष्यति। विद्यालय परिसरे कोरोना नियमानां पालनम् अनिवार्यतया करणीयं भविष्यति। खेलमन्त्रिणा अनुराग ठाकुरेण केन्यादेशस्य नैरोबी नगरे आयोजितानाम् अवर वैश्विकप्रतिस्पर्धायां 1600 परिमितायां मिश्र रिले स्पर्धायां कांस्यपदकं जेतुम् अब्दुल रज्जाक, राशिदः, प्रिया मोहनः, सम्मी कपिलेभ्यः च वर्धापनानि दत्तानि। अनुराग ठाकुरः स्वीय ट्वीट माध्यमेन युवाः विजेतृभ्यः एवमेव विजयपथि अग्रेसरणाय प्रोत्साहनम् अपि दत्तवान्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।